श्रीशैलपुत्री स्तोत्रम् वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च।
वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी
त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं
शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां
शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां
हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेत् भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेत् भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां
हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेद्भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च। वन्दे शैलसुतां देवी त्रिनेत्रां वृषवाहिनीं शूलहस्तां च शान्तां तां शिवपत्नीं मनोज्ञकां हिमगिरिनिवासां तां हिमवद्वन्दितां सदा
सत्यधर्मप्रियां देवीं सर्वमङ्गलकारिणीं चन्द्रशेखरसंयुक्तां गौरवर्णां मनोहरां भक्तानुग्रहकर्त्रीं तां सर्वलोकनमस्कृतां शैलराजतनुजातां सर्वसिद्धिप्रदां शुभां जगतां जननीं वन्दे पावनीं पापनाशिनीं शिवप्रियां महेशानां योगिनीं योगदायिनीं मुक्तिदां भवतारिण्यै प्रणमामि पुनः पुनः त्रैलोक्यसुन्दर्यां देवीं शुद्धसत्त्वसमन्वितां कृपया परमेशान्यां सर्वकामफलप्रदां गिरिजां गिरिजावासां तपस्विन्यां तपोमयीं ज्ञानदां मोक्षदां शान्तां सर्वभूतहितैषिणीं दुर्गां दुर्गविनाशायै भक्तानां सुखदां सदा सिंहवाहिन्यनन्तां तां नमामि शैलपुत्रिकां सर्वाराध्यां महेशान्यां सिद्धिदां सिद्धिप्रदायिनीं भक्तवाञ्छितसिद्ध्यर्थं सर्वसङ्कटनाशिनीं शरण्यां सर्वलोकानां सर्वरोगनिवारिणीं भवभीतिहरां नित्यां वन्दे शैलसुतां शिवाम् एतत् स्तोत्रं पठेत् भक्त्या नवरात्रे विशेषतः लभते च महाशान्तिं सुखसौभाग्यमेव च।